ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। त्रयोदश श्लोकतः उच्चारणं कुर्मः। शक्तिद्वयं हि मायाया शक्तिद्वयं हि मायाया विक्षेपावृत्तिरूपकम् विक्षेपावृत्तिरूपकम् विक्षेपशक्तिर्लिङ्गादि विक्षेपशक्तिर्लिङ्गादिः ब्रह्माण्डान्तं जगत्सृजेत् ब्रह्माण्डान्तं जगत्सेत् सृष्टिर्नाम ब्रह्मरूपे सृष्टिर्नाम ब्रह्मरूपे सच्चिदानन्दवस्तुनि सच्चिदानन्दवस्तुनि अब्धौ फेनादिवत्सर्व अब्धौ वेदाभिवत्सर्व नामरूपप्रसारणा नामरूपप्रसारणा अन्तर्दृग्दृश्ययोर्भेदम् अन्तर्दृग्दृश्ययोर्भेदम् बहिश्च ब्रह्मसर्गयोः बहिश्च ब्रह्मसर्गयोः आवृणोत्यपरा शक्तिः आवृणोत्याशक्तिः सा संसारस्य कारणम् सा संसारस्य कारणम् एवं तत्पदार्थ विमोचने अर्थात तत्पदार्थ शोधने तत्पदार्थ शोधनमित्युक्ते ईश्वर पदार्थ ब्रह्म पदार्थ इति। त्वं पदार्थः तत्पदार्थः इति पदार्थद्वयम् उच्यते। त्वं पदार्थः अर्थात जीवः, तत्पदार्थः अर्थात ईश्वरः अथवा ब्रह्म।
अत्र माया शक्तिः आनीता। एषा माया शक्तिः परमात्मनः एव शक्तिः। परमात्मना परमात्मनः एतया शक्त्या एव सृष्टिः उद्भूयते। पुनः अस्माकं समक्षं दृष्टि एव दृश्यते, यत्र केवलं परमात्मा इति एकमेवाद्वितीयं। केवलं परमात्मा सदैव सौम्येदमग्र आसीत्, सत् एव केवलं परमात्मा। तत्र तस्मिन् परमात्मनि एषा सृष्टिः उत्पन्ना। इदानीं सत् परमात्मा तु न दृश्यते, सृष्टिः दृश्यते। कथम एवं अभवत्? एवं चेत सत् परमात्मनः अपि दर्शनं भवेत् इति आसीत्, सृष्टिः भवतु, परन्तु सत् परमात्मनः दर्शनं तु न भवति, केवलं सृष्टिः एव दृश्यते। तस्य पृष्ठतः किं कारणम्? अतः तदत्र वर्णितं माया एव कारणमस्ति। माया किं करोति? माया द्विधा कार्यं करोति। एकं ब्रह्म परमात्मा यदस्ति तत् यथा सर्वेषां दृष्टिगोचरं न भवेत् इति आवरणं करोति। सर्वेषाम् इत्युक्ते परमात्मा एव भिन्न भिन्नोपाधि दृष्ट्या जीवात्मा इति अभवत्। जीवात्मा एव स्वस्य परमात्म स्वरूपं न पश्यति इत्येव तात्पर्यमस्ति। कथम् एवम् अभवत्? तस्य कृते कारणं दत्तं। परमात्मनः एव शक्ति एषा माया यदा सृष्टिरचनां करोति, सृष्टिं रचयति, तदा स्वस्य एका शक्ति अस्ति आवरण शक्ति। तया आवरण शक्त्या सर्वम् आवृणोति। अनन्तरम् अपरा एषा या शक्ति अस्ति विक्षेप शक्तिः, तया शक्त्या सृष्टेः रचनां करोति। अतः पुरतः एषा या रचना अस्ति सृष्टिः, सा स्थूला अस्ति। तस्मात् इन्द्रियादिभिः ग्रहीतुं शक्यते। स्थूलमेव दृश्यते इत्यस्मात् कारणात् सूक्ष्मं द्रष्टुम् अभ्यासः नास्ति। अतः सूक्ष्मम् इन्द्रियादीनां विषयः अपि नास्ति, अभ्यासः अपि नास्ति। अतः मनसि विचारे तत् न प्राप्यते। एतदर्थं विचारस्य आवश्यकता अस्ति। मानसदृष्ट्या एव तत् द्रष्टुं शक्यते। अतः मनसा एव इदमाप्तव्यम् इति उच्यते। तत् कथं द्रष्टुं शक्यते इत्येव आचार्यः इदानीम् एकैकं सूक्ष्मम् अंशं दर्शयितुं प्रयतते। एतत् दृष्टं चेत् ज्ञातं चेत् अस्माकं कृते सरलं भवेत् इति धिया। अतः एषा या सृष्टिः अस्ति सा सृष्टिः वस्तुतः वास्तविकी सृष्टिः नास्ति एव। यथा जलं जलमात्रमेव अस्ति, तस्मिन् जले वीचिः दृश्यते, तस्मिन् जले बुद्बुदः दृश्यते, तस्मिन् जले फेनः दृश्यते। फेनः अपि जलमेव, बुद्बुदः अपि जलमेव, तरङ्गः अपि जलमेव। जलमेव अस्ति, परन्तु तदेव जलं सागरः इत्यपि उच्यते। सागरः उच्यते, समुद्रः उच्यते। समुद्रः, सागरः, पुनः तस्यैव समुद्रस्य, तस्मिन्नेव समुद्रे जायमानं बुद्बुदादिकं सर्वम् अधिकृत्य बुद्बुदः तरङ्गः। अतः एतत् सर्वं न वास्तविकं, जलमात्रमेव अस्ति। तस्यैव जलमात्रस्य नाम समुद्रः, सागरः। तस्य एव जलमात्रस्य नाम वीचिः, तरङ्गः। तस्मिन् उपाधि दृष्ट्या
समष्टि उपाधि दृष्ट्या सागरः व्यष्टि उपाधिमधिकृत्य जले एव भिन्न भिन्न नामानि। तथैव ब्रह्म परमात्मा ब्रह्म परमात्मनि एव भिन्न भिन्न उपाधि दृष्ट्या भिन्न भिन्न देहाः वर्तन्ते। समग्रा एषा सृष्टिः इति दर्शयितुम् आचार्येण उक्तम्। यतो हि अग्रे ध्यान प्रक्रिया सूचयिष्यते। ध्यान प्रक्रियायां केन प्रकारेण स्वात्मनः स्वरूप विषये बोधः यः प्राप्तः अस्ति तस्मिन् बोधे स्थितिः भवेत् इति अग्रे प्रक्रियां दर्शयिष्यति। अतः तस्मिन् अंतर्गतमेव उक्तम्। इदानीम् एषा शक्तिः या आवरण शक्तिः अस्ति सा आवरण शक्तिः किं करोति? बहिः आवरणं करोति, अन्तः अपि आवरणं करोति। बहिः इत्युक्ते उपाधिमधिकृत्य एकः अहम् मम देहः इति उपाधिः उपाधिभूतः उपाधिस्वरूपेण इदानीम् अहमिति एकम् अस्तित्वं पृथक् अभवत्। इदानीम् अहं मम उपाधिमधिकृत्य मयि अन्तः इति मत्तः बहिः सर्वं बहिः इति चिन्त्यते। अतः बहिः यदेतत् जगत् अस्ति सृष्टिः अस्ति तत्र आवरणं करोति। आवरणं करोति इत्युक्ते परमात्मा परमात्मनि दृश्यमानम् एतद् यत् जगत् अस्ति तस्मिन् केवलं जगत् दृश्यते। परमात्मा जगत् द्वयोः भेदः नास्ति, अर्थात परमात्मा न दृश्यते इति नास्ति। यतो हि परमात्मनि एव जगत् दृश्यते चेत् यदि पात्रे जलं दृश्यते चेत् पात्रमपि दृश्यते एव, परन्तु दृष्टिः कुत्र अस्ति? केवलं जले। एवमेव परमात्मा अपि दृश्यते एव, परन्तु दृष्टि कुत्र अस्ति? केवलं सृष्टौ जगति। तस्य कारणं किमस्ति? आवरणमेव। अतः बहिः परमात्मनः परमात्मनि च जगति च इति एषा या भिन्नता अस्ति तां भिन्नतां न दर्शयति आवरणशक्त्या, अपितु एकमेव दर्शयति। भेददर्शनं न भवति। तथैव अन्तः अपि आवृणोति अपरा शक्तिः, सा संसारस्य कारणं भवति। एका शक्तिः अन्तर्दृग्दृश्ययोः भेदं बहिः च ब्रह्मसर्गयोः भेदम् आवृणोति। एवं एषा या अपरा शक्तिः अस्ति आवरण शक्तिः, एषा आवरण शक्तिः एव संसारस्य कारणम् इति अस्माभिः पूर्व विचारितम्। इत्युक्ते समस्या विक्षेप शक्तौ नास्ति, समस्या कुत्र अस्ति? आवरण शक्तौ अस्ति। यदि आवरण शक्ति विषये सम्यक् ज्ञातं चेत् विक्षेप शक्तेः किमपि हानिः विक्षेप शक्ति द्वारा हानिः नास्ति। अस्ति, दृश्यते तावदेव। यथा मृगया जलं मृगजलं दृश्यते दृश्यते पश्यामः, परन्तु तेन भीतिः नास्ति, भयं नास्ति, तत्र पङ्कः नास्ति, जलं दृश्यते। तेन जलेन तृषा निवृत्तिः न भविष्यति, स्नानं कर्तुं न शक्यते, दृश्यते इति मात्रं भवति। तद्वदेव। अतः एतद् उक्त्वा इदानीम् एतद् यद् उक्तम् इत्युक्ते परमात्मा परमात्मा एव इदानीं मायाशक्त्या आवृतः। मायाशक्त्या आवृतः इत्युक्ते परमात्मा एव मायाशक्तिमधिकृत्य इदानीम् एक समष्टिदेहः अभवत्। एतस्मिन् समष्टिदेहे एव
समग्रं ब्रह्मांडान्तं जगत् स्थितमस्ति इति। अतः परमात्मा एव यदा समष्टिदेहेन वर्तते तदा तस्मिन् परमात्मनि एव भिन्न भिन्न देहाः एते सर्वे व्यष्टिरूपेण उच्यन्ते। एकैकस्य एकैकः देहः। मम देहः मम व्यक्तिगतम्, भवतः देहः भवतः व्यक्तिगतम्, भवत्याः देहः भवत्याः व्यक्तिगतम्, तदेव उच्यते व्यष्टिदेहः। एवं एते व्यष्टिदेहाः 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 एव कार्यं कुर्वन्ति। अर्थात् अस्माकं वयमेव किमपि कार्यं कुर्मः, विचारयामः, पठामः, पाठयामः, शृणुमः, श्रावयामः, कार्यं कुर्मः, कारयामः, खादामः, खादयामः। अर्थात् सर्वमपि कार्यं सर्वोऽपि व्यवहारः अत्रैव वर्तते। अयं व्यवहारः एषः यः वर्तते सः व्यवहारः येन देहेन क्रियते सः देहः व्यावहारिकदेहः इति उच्यते। परन्तु देहः स्वयं किमपि कर्तुं न शक्नोति, जडपदार्थः अस्ति। अतः व्यावहारिकता कुतः आगच्छति? चेतन संसर्गात् आगच्छति। अर्थात चैतन्यस्य चितिच्छाया या प्राप्ता अस्ति, चैतन्यस्य छाया, तया छाया एव एषा शक्ति प्राप्ता अस्ति। तस्मात् एवं एषः क्रमः कुतः अस्ति, कस्मात् कारणात् अस्ति इति दर्शयितुम् इदानीम् अत्र वर्णनं क्रियते। अग्रिमश्लोकं पश्यामः। साक्षिणः पुरतो भातम् साक्षिणः पुरतो भातं लिंगम देहेन संयुतम् लिंगं देहेन संयुतं चितिच्छाया समावेशात् चित्तच्छाया समावेशात् जीवस्याद् व्यावहारिकः जीवस्य व्यावहारिकः साक्षिणः पुरतो भातं लिंगं देहेन संयुतं छाया छाया समावेशात् जीवस्याव्यावहारिकः साक्षिणः पुरतः भातं लिंगम देहेन संयुतम् चितिच्छाया समावेशात् जीवः स्यात् व्यावहारिकः इति पदच्छेदः। साक्षिणः पुरतः भातम् देहेन संयुतं लिंगम्, देहेन संयुतं लिंगम साक्षिणः पुरतः भातम् चितिच्छाया समावेशात् जीवः व्यावहारिकः स्यात्। साक्षिणः पुरतः भातम् अर्थात साक्षी तस्य पुरतः। अत्र प्रथमं पश्यामः लिंगम देहेन संयुतम्। लिंगम अर्थात लिंग शरीरम। लिंग शरीरम इत्युक्ते सूक्ष्म शरीरम। सूक्ष्म शरीरम इत्युक्ते अंतःकरणं यदुच्यते तस्मिन् अंतःकरणे पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि पंच प्राणाः पुनः तस्य अंतःकरणस्य
कार्य भेदात चतुर्धा वृत्ति, अर्थात संकल्प विकल्पात्मिका वृत्ति अस्ति। संशयात्मिका वृत्ति यदा या उच्यते, संकल्प विकल्पम करोति, सा वृत्ति मनः इति उच्यते। अर्थात अंतःकरणस्य मनोवृत्ति। निश्चयात्मिका या वृत्ति अस्ति, सा वृत्ति बुद्धिः इति उच्यते। अंतःकरणस्य वृत्ति एव, अतः बुद्धिवृत्तिः। सर्वः कृतः व्यवहारः तत्सर्वं स्मरणे तिष्ठति। स्मरणात्मिकाया एषा अंतःकरणस्य एव वृत्तिः अस्ति, अतः सा वृत्तिः चित्तवृत्तिः इति उच्यते। पुनः अहं करोमि, अहम् इति एवं तत्र अहंकारं करोति, अधिकारं दर्शयति इति अंतःकरणस्य एषा एका अपरा वृत्तिः अस्ति, अहं वृत्तिः। अतः मनः, बुद्धिः, चित्तम्, अहंकारः इति अंतःकरणस्य वृत्तयः सन्ति। अंतःकरणम् एव इति वक्तुं शक्यते, परन्तु कार्यभेदात् पृथक् पृथक् कार्यमस्ति। एतस्मात् कारणात् पृथक् पृथक् नामानि अंतःकरणस्य वृत्तेः अर्थात् एतासां वृत्तीनां प्रदत्तानि। एतत् सर्वम् आहत्य लिङ्गदेहः इति उच्यते। लिङ्गदेहः इत्युक्ते सूक्ष्मदेहः इति उच्यते। लिङ्गदेहः, लिङ्गदेहे विद्यमानं सर्वमपि इन्द्रियादिकम् एतत् सर्वं व्यवहरति। इत्युक्ते ज्ञानेन्द्रियाणि सन्ति, तैः इन्द्रियैः ज्ञानकार्यं भवति। चक्षुरिन्द्रियद्वारा रूपज्ञानं, तथैव रसनेन्द्रियद्वारा रसज्ञानम्, एवं ज्ञानव्यवहारः क्रियते एतैः इन्द्रियैः। तथैव आदानप्रदानादिव्यवहारः, ग्रहणादिव्यवहारः क्रियते कर्मेन्द्रियैः। यत्किमपि प्राप्तं गृहीतं तत् समीपं स्थाप्यते। अतः ततः ममता इति भवति। मम इति मया कृतं, मया प्राप्तं, मम प्रयत्नेन। अतः तत्र यत्र अहम् अहम् इति आसीत्, अहं करोमि, अहं पश्यामि, इदानीं मया दृष्टं, मया कृतं, मम इति तत्र ममता भवति। अहंता ततः ममता, व्यवहारः एव अस्ति। इदानीम् अहंता ममता एतत् यत् एतेषु वस्तुषु पदार्थेषु विषयेषु प्राप्तम्, एतत् सर्वमेव आहत्य उच्यते व्यवहारः। अयं व्यवहारः सूक्ष्मदेह द्वारा साक्षात् कर्तुं न शक्यते, भवितुं नार्हति। अतः सूक्ष्मदेहः स्थूलदेहेन सह तादात्म्यं प्राप्नोति। तदा स्थूलदेहः सर्वमपि व्यवहारं करोति। आहत्य स्थूलदेहद्वारा यदा व्यवहारः भवति, तदा स्थूलदेहस्य व्यवहाराय कारणं किमस्ति? सूक्ष्मदेहः अस्ति। सूक्ष्मदेहद्वारा एव व्यवहारः सम्भवति। यथा स्थूलदेहः जडपदार्थः अस्ति, सूक्ष्मदेह संबंधं संपर्कं प्राप्य करोति। अन्यथा यदा प्राणाः निर्गच्छन्ति,
मृत्युः इति उच्यते तदा स्थूलदेहः तु तत्र भवति, परन्तु सः स्थूलदेहः व्यवहारं कर्तुम् असमर्थः, यतोहि तस्मात् स्थूलदेहात् सूक्ष्मदेहः निर्गतः। सूक्ष्मदेहः निर्गतः चेत् स्थूलदेहः किमपि कर्तुं न शक्नोति, सामर्थ्यं नास्ति। प्रतिदिनम् अस्माकं सर्वेषाम् अनुभवः अस्ति। निद्राकाले निद्रायां स्थूलदेहः न किमपि व्यवहारं कर्तुं शक्नोति। स्थूलदेहस्य पुरतः आगत्य यदि कश्चन अपशब्दान् वदति चेदपि तस्मिन् स्थूलदेहे कापि प्रतिक्रिया न भवति। जागृत अवस्थायां यदि कश्चन अपशब्दान् वदति तदा प्रतिक्रिया भवति। यथा प्रतिक्रिया जागृत अवस्थायां तथा सुषुप्त्यवस्थायां प्रतिक्रिया नास्ति एव, यतोहि तस्मिन् समये इन्द्रियादीनि सर्वाणि अपि स्वस्वकारणे लयं प्राप्नुवन्ति। यस्मिन् कारणे लयं प्राप्नुवन्ति तत् कारणरूपम् उपाधिदृष्ट्या तदपि उच्यते कारणदेहः। अर्थात इन्द्रियादीनि सर्वाणि मनः बुद्धिः इत्यादीनि एतत् सर्वमपि स्वस्वकारणे लयं प्राप्नोति। यत्र लयं प्राप्नोति तदेव तस्य कारणम् इति उच्यते, यतोहि कार्यं कारणात् उत्पद्यते। यत् किमपि यस्मात् उत्पद्यते तदेव तस्य कारणम्। इन्द्रियादीनि सर्वाणि यस्मात् उत्पन्नानि तदेव तस्य कारणम्। अतः व्यष्टि देहस्य इत्युक्ते एकैकस्य स्वतन्त्रस्य देहस्य अंतःकरणम् इत्यादिकं यदस्ति तत्र एव व्यष्टिकारणदेहः इति। व्यष्टिकारणदेहस्य समष्टिकारणात् व्यष्टिदेहः प्राप्तः, समष्टिदेहादेव। अतः एतस्यपि कारणं समष्टिदेहः इति अस्माभिः पूर्वं पठितम्, उपनिषत्सु दृष्टम्। तदेव महत् इति उच्यते, महदहंकारः इति। एवं व्यष्टिस्तरे कारणदेहे सूक्ष्मदेहः लयं प्राप्नोति। पुनः तस्मात् एव कारणदेहात् सूक्ष्मदेहः यदा व्यवहारार्थं सन्नद्धः भवति तदा सा एव अवस्था जाग्रत अवस्था इति उच्यते। तस्याम् अवस्थायां व्यवहारः भवति। अर्थात् कारणदेहात् सूक्ष्मदेहं प्रति, सूक्ष्मदेहात् स्थूलदेहं प्रति एवं देहानां व्यवहारः अस्ति। इदानीम् अंतःकरणम्, अंतःकरणं लिंग अथवा इदं लिंगदेहः यदुच्यते इत्युक्ते इन्द्रियादिकं सर्वमपि एतेषां यत् कारणमस्ति तत् कारणमपि जडपदार्थः एव। तस्मिन् जडे अपि सामर्थ्यं तु नास्ति। तत् सामर्थ्यं कुतः प्राप्तम्? तत् सामर्थ्यं प्राप्तं चैतन्यद्वारा। चैतन्याभासः चिदाभासः इति उच्यते। अतः चिदाभास द्वारा चैतन्यं प्राप्य लिंगदेहः चिदवत् प्रतीयते, चैतन्यवत् प्रतीयते। लिंगदेहः चैतन्यवत् यत् प्रतीयते तस्मात् एव ततः एव सूक्ष्मदेहः संबंधं प्राप्य संपर्कं प्राप्य
इत्युक्ते लिङ्गदेहः यः अस्ति तस्मात् लिङ्गदेहात् सूक्ष्मदेहात् एव स्थूलदेहः अपि सम्पर्कं प्राप्नोति, सम्बन्धं प्राप्नोति। एवं स्थूलदेहपर्यन्तं प्राप्तः एषः सम्बन्धः यत्र चेतनता अस्ति, यस्मात् चेतनता अस्ति तत् एव मुख्यं कारणं भवति। इदानीं चैतन्यं स्वयं चेतनः परमात्मा, परमात्मायाः एषायाः छाया यस्मात् एतत् सर्वम् अस्माकं पुरतः इदानीं दृश्यते। परमात्मा स्वयं चैतन्यं स्वयं अकर्ता अस्ति, असङ्गः अस्ति, तस्य तु सङ्गः नास्ति, तस्मिन् कर्तृत्वं नास्ति, व्यवहारः नास्ति। व्यवहारः नास्ति चेत् अपि चैतन्यस्य छाया इति कारणेन देहे यः व्यवहारः अस्ति सः एव व्यवहारः चैतन्ये आरोप्यते। यदा चैतन्ये सः व्यवहारः आरोप्यते तदा तं व्यवहारम् अधिकृत्य अयं चेतनः जीवः इति उच्यते। इत्युक्ते तस्य कश्चन क्रमः अस्ति। देहेन संयुतं यदा भवति, लिङ्गदेहेन संयुतम् इत्युक्ते अधः पश्यतु, चितिच्छाया समावेशात् चैतन्यस्य छाया यदा चैतन्यस्य छायायाः समावेशः भवति तदा अयं लिङ्गदेहः, लिङ्गदेहः पुनः लिङ्गदेहस्य लिङ्गदेहेन संयुतम् अर्थात् लिङ्गदेहेन सह सम्बन्धं प्राप्य स्थूलदेहः अपि कार्यं कर्तुं समर्थः भवति। स्थूलदेहेन कार्यं भवति। स्थूलदेहः लिङ्गदेहः इति द्वयोः मूलं कारणं किमस्ति? चैतन्यं, साक्षी। अतः पश्यतु, साक्षिणः पुरतः भातम्। साक्षिणः पुरतः भातम् इत्युक्ते साक्षी चैतन्यं, तस्य पुरतः, तस्य समीपे भातम्। भातम् इत्युक्ते प्रकाशितं, भासितं। लिङ्गदेहेन संयुतम् अर्थात् लिङ्गदेहेन सह तादात्म्यं प्राप्य चितिच्छाया समावेशात् चैतन्यस्य छायया सह संयुक्तः सन् चैतन्यस्य छायायाः समावेशं प्राप्य जीवः अयं व्यावहारिकः इति उच्यते। इत्युक्ते चैतन्यं स्वयं अव्यवहार्यम् अस्ति, असंगम अस्ति। असंगम चैतन्यम्, अव्यवहार्यं चैतन्यम्, अक्रियं चैतन्यं, सर्वविशेषण रहितं चैतन्यं। तदेव चैतन्यं विशेषणं प्राप्य, तदेव चैतन्यम् उपाधिं प्राप्य अत्र इदानीं व्यवहारार्हः भवति। यस्मिन् व्यवहारः नास्ति सः इदानीं व्यावहारिकः इति उच्यते। कथमुच्यते? स्थूलदेह द्वारा व्यवहारः संभवति, परन्तु स्थूलदेहे व्यवहारं कर्तुं तु सामर्थ्यं नास्ति। स्थूलदेहे व्यवहारस्य सामर्थ्यं कुतः प्राप्यते? सूक्ष्मदेह द्वारा प्राप्यते। सूक्ष्मदेह द्वारा प्राप्यते, तदा स्थूलदेहः व्यवहारं करोति। इदानीं यदि पश्यामः तर्हि वस्तुतः स्थूलदेहः व्यवहारकर्ता नास्ति, व्यवहारकर्ता तु सूक्ष्मदेहः अस्ति। परन्तु स्थूलदेहम् अधिकृत्य अहं गच्छामि, अहं वदामि, सः गच्छति, सः व्यवहरति, भवान् एव एवम् उक्तवान्, भवती एवम् उक्तवती इति सर्वं निर्दिश्यते। अतः स्थूलदेहः एव तत्र उच्यते। परन्तु स्थूलदेहे व्यवहार सामर्थ्यं नास्ति।
आहत्य सूक्ष्मदेह कारणात् प्राप्तम्। इदानीं सूक्ष्मदेहः अपि स्थूलदेहवतेव अस्ति, तस्मिन्नपि सामर्थ्यं नास्ति, परन्तु तत् सामर्थ्यं कुतः प्राप्तं? चैतन्यात् प्राप्तं, चैतन्यस्य छाया द्वारा प्राप्तं। चैतन्यस्य छाया द्वारा प्राप्तम् इत्युक्ते चैतन्यस्य छाया एषा या अस्ति, छाया एव अस्ति। छाया वस्तुतः चैतन्यस्य इति यदा वदामः तदा मूलं कारणं किमस्ति? चैतन्यं। चैतन्यम् एव मूलं कारणमस्ति। मूलं यत् चैतन्यम् अस्ति तस्य तत् चैतन्यं तु असङ्गम्। असङ्गत्वात् व्यवहारः नास्ति एव। तथापि सः एव परमात्मा चैतन्यं ब्रह्म एतेन क्रमेण स्थूलदेह पर्यन्तमागत्य व्यावहारिकः इति उच्यते। तदा यदा व्यावहारिकः इति उच्यते तदा सः एव जीवः इति। व्यावहारिकः परमात्मा एव जीवरूपेण व्यावहारिकः परमात्मा इति अभवत्। इत्युक्ते जीवः एव व्यावहारिकः, अतः जीवः व्यावहारिकः स्यात्। एतेन क्रमेण वयम् अस्माकं विषये विचारं कुर्मः। वास्तविकतया अहं कः इति विचारः क्रियते चेत् चैतन्य परमात्मा एव, चेतनः एव अहम् अंतःकरणं प्राप्य अंतःकरणेन सह तादात्म्यं प्राप्य प्रमाण प्रमेय व्यवहारम् आरब्धवान्। तस्मादहं प्रमाता। प्रमाण प्रमेण व्यवहारम् आरभ्य अहम् इदानीं प्रमाण प्रमेण व्यवहार द्वारा यदा प्रमाता अस्मि, व्यवहारकर्ता अभवम्। इदानीं मम प्रमाण प्रमेय व्यवहारः, मम व्यवहारं सर्वमपि अयम् अहम् एषः यः प्रमाता, तस्य एव सर्वम् अहं साक्षी रूपेण पश्यामि। इत्युक्ते देहद्वारा जायमानं कार्यं व्यवहारः, सूक्ष्मदेह धर्मः सूक्ष्मदेह कार्यं, तथैव कारणदेहं प्राप्य कारणदेहादेव सूक्ष्मदेहः पुनः प्रवृत्तौ भवति। सूक्ष्मदेहः स्वयं कर्तुं न शक्नोति, स्थूलदेहद्वारा प्रवृत्तिमाचरति। एतत् सर्वमपि यदा वयं पश्यामः, विवेकेन यदा चिन्तयामः, तदा अहं साक्षी इति भेदः तत्र स्पष्टतया ज्ञायते। अतः यथा उच्यते मुण्डकोपनिषदि द्वासु पर्ण सयुजा सखायो, इत्युक्ते द्वौ पक्षिणौ स्तः, सुपर्णौ स्तः, सयुजौ स्तः, सखायौ स्तः, तयोः एकः पिप्पलं स्वादवत्ति अनश्नन्नेकः अभिचाकशीति। एकः केवलम् उपविष्टः अस्ति, पश्यन् भवति। एकः सर्वं भुङ्क्ते, लवणं मधुरं कटु क्षारं सर्वमपि अनुभवं प्राप्नोति। यः पश्यन् भवति सः एव असङ्गः परमात्मा। अत्र एतैः शब्दैः शब्दभेदं यदि दृष्ट्वा विचारयामः तर्हि चैतन्यम् इति, चैतन्यस्य छाया इति, छायामधिकृत्य अंतःकरणं तस्य व्यवहारः इति। तस्मादेव स्थूलदेह पर्यन्तम् आहत्य अंततो गत्वा किं नाम प्राप्तं? जीवः इति। अतः अयं जीवः व्यावहारिकः स्यात् इति व्यावहारिकः जीवः अभवत्। एवम् एतदुक्त्वा अनन्तरं द्वयोः भेदं दर्शयति। एकः प्रमाता, एकः साक्षी। अर्थात एतस्य प्रमातुः प्रमाण प्रमेय व्यवहार दृष्ट्या
व्यावहारिकत्वं यदस्ति तद व्यावहारिकत्वं साक्षिणि अपि आरोप्यते, अर्थात साक्षी अपि तदंतर्गतं भवति इति। अंतर्गतं भवति इत्युक्ते तदंतर्गतं नास्ति तथापि भवति। तेनेव यस्य जन्म नास्ति तस्य जन्म इति निर्दिश्यते, यस्य मरणं नास्ति तस्य मरणम् इति निर्दिश्यते। यः सुखस्वरूपः अस्ति सः सुखं प्राप्स्यति इति निर्दिश्यते। दुःखम् इति नास्त्येव सः दुःखी इति अनुभूयते। एवं एतत् सर्वं कारणमपि ततः एव आगच्छति इति अत्र विषयं दर्शयितुम् अग्रिमश्लोकः अस्ति। श्लोकं पश्यामः। अस्य जीवत्वमारोपात् अस्य जीवत्वमारोपात् साक्षिण्यप्यवभासते साक्षिण्यप्यवभासते आवृतौ तु विनष्टायाम् आवृतौ तु विनष्टायाम् भेदे भाते पयाति तत्। भेदे भेदे भाते पयाति तत्। अस्य जीवत्वमारोप्य साक्षिण्यप्यवभासते आवृतौ आवृतौ तु विनष्टायाम् भेदे भाते पयाति तत्। अस्य जीवत्वम् आरोपात् साक्षिणि अपि अवभासते आवृतौ तु विनष्टायाम् भेदे भाते अपयाति तत्। अस्य जीवत्वम् आरोपात् साक्षिणि अपि अवभासते। अन्वयः साक्षादेव अस्ति। अस्य इत्युक्ते अस्य प्रमातुः, अयम् एषः यः प्रमाता। प्रमाता इत्युक्ते प्रमाण प्रमेय व्यवहार कर्ता, तस्मादेव व्यावहारिकः अभवत्। अतः अयं व्यावहारिकः जीवः यदा उच्यते तदा व्यावहारिकः जीवः इत्युक्ते प्रमाता। जीवः इति किमर्थम् उच्यते? जीवु प्राणधारणे इति धातुः अस्ति। अतः जीवु इति धातुमधिकृत्य क्रियापदमधिकृत्य अयं प्राणधारणं करोति, तस्मात् जीवः इति उच्यते। प्राणधारणं करोति इत्युक्ते प्राणान् धृत्वा एव व्यवहरति, अतः व्यावहारिकः। व्यवहारः इत्युक्ते प्रमाण प्रमेय व्यवहारः। प्रमाण प्रमेय व्यवहारः इत्युक्ते इन्द्रियादिकं प्रमाणम् इन्द्रिय व्यवहारं करोति। इंद्रिय व्यवहारं करोति इत्युक्ते यथा चक्षुः इति इन्द्रियं, चक्षुः इन्द्रियम् इति प्रमाणम्। इदानीं चक्षुः इन्द्रियं किं करोति? यदा उच्यते एषा लेखनी इति उच्यते तदा नेत्रं यदस्ति चक्षुः, चक्षुवृत्तिः इत्युक्ते चक्षुरिन्द्रियस्य वृत्तिः लेखनी पर्यन्तं गच्छति। लेखनी पर्यन्तं यदा गच्छति लेखनीं व्याप्नोति। सर्वत्र दृष्टि न व्याप्नोति चेत् अर्धमेव ज्ञानं भवति। संपूर्णा लेखनी यदि ज्ञायते तर्हि संपूर्णां लेखनीं व्याप्नोति चक्षुषः वृत्ति। यदा चक्षुषः वृत्ति संपूर्णां लेखनीं व्याप्नोति तदा परिणामतः लेखन्याः बोधः भवति। अर्थात् लेखनी इति विषयः, लेखनी इति विषयः, विषयः एव अस्ति प्रमेयः। अर्थात् प्रमाण द्वारा यस्य मापनं क्रियते
तदेव अस्ति प्रमेयः। प्रमाणमिति चक्षुरिन्द्रियं, चक्षुरिन्द्रियस्य वृत्तिः विषयं मापयति। यदा विषयं मापयति तदा प्रमेयम् इति विषयः। इदानीं प्रमाण प्रमेय द्वयोः मध्ये व्यवहारः अभवत्। प्रमाण प्रमेय व्यवहारेण प्रमेयस्य बोधः भवति। इत्युक्ते इयं लेखनी इति ज्ञानम् अभवत्। अतः ज्ञानम् उच्यते प्रमा। वस्तुत्रयम् अभवत्, प्रमाणं, प्रमेयं, प्रमा। इदानीं प्रमाणस्य अर्थात प्रमाण प्रमेय व्यवहारं करोति, तस्मात् प्रमा यस्य उत्पद्यते, ज्ञानं यस्य भवति, सः प्रमाता इति उच्यते। अतः प्रमाता प्रमाण प्रमेय व्यवहारं करोति, तस्मात् तस्य प्रमा ज्ञानं भवति इति। चक्षुरिन्द्रियम् अधिकृत्य एवमेव सर्वाणि इन्द्रियाणि सन्ति, सर्वमपि अधिकृत्य एवमेव अस्माभिः अवगन्तव्यम्। अर्थात् तस्मात् एव व्यवहारकर्ता इति उच्यते। अतः प्रमाता इति व्यवहारकर्ता। अत्र जीवत्वम् इति अभवत्। कस्य जीवत्वम्? प्रमातुः जीवत्वम्। प्रमातुः प्रमाता एव व्यावहारिकः जीवः, जीवः स्यात् व्यावहारिकः इति एतद् यदुक्तं पूर्वश्लोके। अतः अस्य एव जीवत्वं, प्रमातुः एव जीवत्वम् आरोपात्। प्रमातुः यत् जीवत्वम् इति आरोपितम्, अर्थात प्रमाता इति एतद् यदभवत् सः एव प्रमाता। कुत्र अवभासते? साक्षिणि अपि अवभासते। अर्थात साक्षी चैतन्यं यदस्ति तस्मिन् साक्षी चैतन्ये अपि अयं प्रमातः, एतस्य प्रमातुः एतद् यत् जीवत्वम् अस्ति तत् जीवत्वं तत्र आरोप्यते। यदा तत्र आरोप्यते तदा तस्मात् कारणात् अर्थात साक्षी अपि जीवः इति उच्यते। इदानीं द्रष्टा इति अनन्तरं दृश्यम् इति अनयोः एकमेकम् अभवत्, द्वयमपि। प्रमाता इत्युक्ते अंतःकरणम्। अंतःकरणं चैतन्यस्य छायां प्राप्य प्रमातृत्वं प्राप्नोति। अतः प्रमाता अस्ति अंतःकरणम्। अंतःकरणस्य प्रमातृत्वम् इदानीं कुत्र आरोपितं? चैतन्ये इति एव तात्पर्यमस्ति। अस्य प्रमातुः जीवत्वं तज्जीवत्वं स्वीकृत्य तस्मात् कारणात् एव साक्षिणि अपि तस्य आरोपः क्रियते। अतः साक्षिणि अपि अवभासते। इदानीं मूलं कारणं किमस्ति? आवरणमेव अस्ति। साक्षी चैतन्यम् अनन्तरं प्रमाता अंतःकरणम्, द्वयोः एकमेकता ऐक्यं यदभवत् तदैक्यं तद् यद् ऐक्यम् अस्ति इत्युक्ते साक्षी चैतन्यं न प्रतीयते, अंतःकरणमपि पृथक् न प्रतीयते, एकमेव प्रतीयते। यदि साक्षी चैतन्यं पृथक्तया भवति, अंतःकरणं पृथक्तया भवति, तर्हि द्वयोः भेदः स्पष्टः भवति। द्वयोः भेदः स्पष्टः नास्ति। किमर्थं नास्ति? आवरण शक्ति द्वारा, अज्ञान शक्ति द्वारा। अज्ञान शक्ति द्वारा एव न ज्ञायते, आवरण शक्ति द्वारा, अविद्या द्वारा न ज्ञायते। परंतु अविद्या ज्ञानेन नश्यति, नश्यते च, नष्टं प्राप्नोति। अज्ञानं ज्ञानेन नश्यति। एवं यदा अज्ञाननाशः भवति, अविद्यानाशः भवति,
तदा भेदः स्पष्टः भवति। यदा भेदः स्पष्टः भवति, तो भेदः इत्युक्ते अज्ञानम् इत्युक्ते आवरणम्। आवरणमिति मायायाः एषा एका शक्ति। आवरणनाशे सति आवृतौ तु विनष्टायाम्, यदा आवरणनाशः भवति तदा भेदे भाते, तदा भेदः स्पष्टः भवति। इत्युक्ते चैतन्यं चैतन्यमिति, अंतःकरणम् अंतःकरणमिति द्वयम् यदा स्पष्टं भवति तदा भेदे भाति तत् अपयाति। तत् इत्युक्ते तत् जीवत्वमपि अपयाति, जीवत्वमपि गच्छति। अत्र पदद्वयमस्ति, प्रमाता अनन्तरं साक्षी। एतत् शब्दद्वयम् अस्माभिः किञ्चित् टेक्निकली ज्ञातव्यम्। प्रमाता इत्युक्ते अंतःकरण विशिष्ट चैतन्यं प्रमाता। आवश्यकं चेत् लिखन्तु, अंतःकरण विशिष्ट चैतन्यं प्रमाता। साक्षी इत्युक्ते अंतःकरणोपहित चैतन्यं साक्षी। अंतःकरणोपहित चैतन्यं साक्षी। अत्र पदद्वयं नूतनतया प्राप्तम्। एकं विशिष्ट चैतन्यं, द्वितीयम् उपहित चैतन्यम्। विशिष्ट चैतन्यं किम्, उपहित चैतन्यं किम्? चैतन्यं तु चैतन्यमेव। यदा विशिष्ट चैतन्यमिति उच्यते तदा विशेषितं, विशिष्टम् अर्थात् विशेषितं। विशेषणम् इत्युक्ते भेदः। विशेषणम् इत्युक्ते भेदः। विशिष्यते अर्थात् अन्येभ्यः भेदं प्राप्नोति इत्यर्थः। उदाहरणं यथा दश वस्त्राणि सन्ति। जनानां पैंट शर्ट इत्यादिकं भवति खलु। दश शाटिकाः सन्ति। इदानीं दशसु रक्तवर्णीयां शाटिकाम् आनयतु इति यदा उच्यते तदा रक्तम् इति दश शाटिकाः, सर्वाः अपि शाटिकाः सन्ति, परन्तु सर्वासु शाटिकासु रक्तत्वम् इति रक्तवर्णः एकां शाटिकां पृथक् करोति, भेदं करोति। नव अपेक्षया दशमी एषा शाटिका भिन्ना अस्ति इति। कथं भिन्नत्वं प्राप्नोति? रक्तवर्णेन। अतः तस्याः शाटिकायाः विशेषणम् अर्थात् यस्मात् विशिष्यते, भेदं प्राप्नोति, तत् अस्ति रक्तवर्णः। इदानीं रक्तवर्णः शाटिका द्वयं पृथक् पृथक् अस्ति वा? रक्तवर्णम् आनयतु शाटिका मास्तु इति उक्ते सति शक्यते? न शक्यते। केवलं शाटिकामेव आनयतु, रक्तवर्णः मास्तु, न शक्यते। इत्युक्ते इदं विशेषणम् अर्थात अयं रक्तवर्णः शाटिकायाम् अंतर्भूतम् अभवत्। यदा शाटिकायाम् अंतर्भूतम् अभवत् तदा अंतर्भूत शाटिका रक्तशाटिका इति उच्यते। तथैव अंतःकरणं चैतन्ये, साक्षी चैतन्ये यदा अंतर्भूतमिति भवति, अंतर्भूतमिति भवति अर्थात
अंतर्भूतं भवितुं तु नार्हति, परंतु आरोप द्वारा अंतर्भूतता प्राप्ता। यदा अंतर्भूतता प्राप्ता तदा इदमेव चैतन्यं विशिष्टम् इति उच्यते। अंतःकरणेन विशिष्टम् इति भवति। अतः अंतःकरण विशिष्ट चैतन्यम् इत्युक्ते अंतःकरणं पश्यति चेत् चैतन्यं विना न पश्यति, चैतन्यं पश्यति चेत् अंतःकरणं विना न पश्यति। यथा शाटिकां पश्यति चेत् रक्तवर्णमपि अथवा हरितवर्णं यद् विशेषणं पश्यति तद् रक्तवर्णं पश्यति चेत् तत्र अन्येषु वर्णेषु पृथक् वर्णः इति शाटिकायाः, अतः शाटिकामपि पश्यति। शाटिकां रक्तवर्ण भिन्नं न पश्यति, रक्तवर्णं शाटिका भिन्नं न पश्यति। अन्यत्र द्रष्टुं शक्यते, तत्र न शक्यते। अतः अंतःकरणं तन्मयं दृश्यते। एवं यदा भवति तदा अंतःकरण विशिष्ट चैतन्यम् इति उच्यते। अंतःकरण विशिष्ट चैतन्यमेव प्रमाता इत्युक्ते प्रमाण प्रमेय व्यवहारार्थं मूलं कारणं तु अंतःकरण विशिष्ट चैतन्यमेव, परंतु पृथक्त्व तत्र न दृश्यते, पृथक्त्वं नास्ति, न प्रतीयते। इत्यस्मात् कारणात् उपाधि इत्युक्ते किम्? उपाधि इत्युक्ते किम्? बहिः स्थित्वा एव तत् तस्मिन् आरोप्यते, तद उपाधि उच्यते। शास्त्रेषु उदाहरणम् उच्यते। कश्चन एकः पृच्छति देवदत्तस्य गृहं कुत्र अस्ति। तदा ग्रामे बहूनि गृहाणि आसन्। दूरतः एकः पश्यतु उपरि पश्यतु, एकस्मिन् गृहे मयूरः दृश्यते खलु? दृश्यते। तत्र किञ्चित् दूरे पश्यतु, काकः दृश्यते खलु? काकः दृश्यते। यस्मिन् गृहे काकः उपविष्टः अस्ति तद् गृहं देवदत्तस्य। अर्थात् देवदत्तस्य गृहं कुत्र? काकः उपविष्टः तत्। काकः उपविष्टः तत् गृहं यदा देवदत्तस्य उच्यते तदा तस्य देवदत्तस्य गृहस्य काकः विशेषणं नास्ति, उपाधि अस्ति। यतोहि विशेषणं चेत् पृथक् कर्तुं न शक्यते, उपाधि चेत् पृथक् अस्ति। एकं पाषाणं क्षिपति चेत् काकः गच्छति, किञ्चित् विचारं करोति चेत् काकः इति भिन्नः, गृहम् इति भिन्नम् अवगन्तुं शक्यते। एवं भेदः अस्ति उपहितं विशिष्टम् इत्यनयोः मध्ये। उपहितम् अपि आरोपः एव, विशिष्टमपि आरोपः, परन्तु विशेषणम् अन्तर्भूतं सत् विशेषणं भवति। उपहितम् अन्तर्भूतं न भवति, बहिः स्थित्वा एव उपहितं भवति। अतः उपाधि इति उपाधिमधिकृत्य यदा उच्यते तदा साक्षी इति उच्यते। इत्युक्ते सर्वं जानाति पश्यति चैतन्यमेव अस्ति, परन्तु चैतन्यं स्वयं तस्मिन् लिप्तः नास्ति। लिप्तः नास्ति चेदपि अत्र आरोपः क्रियते। तस्मिन् चैतन्ये कः आरोपः क्रियते? जीवत्व आरोपः क्रियते। इत्युक्ते अहं भवान् भवति इति यदा उच्यते तदा साक्षी चैतन्यमेव अस्ति। तस्मिन् साक्षी चैतन्ये एव आरोपेण एवं व्यवहारः क्रियते इति। अतः साक्षी इति जीवः इति इत्यनयोः मध्ये कश्चन भेदः इदानीम् अस्माभिः ज्ञातः। अत्र पश्यतु, अस्य इत्युक्ते अस्य जीवस्य प्रमातुः जीवत्वम् आरोपात् अस्ति। अर्थात् प्रमातुः अपि यत् जीवत्वम् अस्ति एतस्मिन् यदा प्रमाता इति उच्यते, जीवः यदा उच्यते तदपि आरोपः एव अस्ति।
न तु वास्तविकतया, परन्तु अत्र तथा अंतर्भूतं जातमस्ति येन साक्षी इति जीवः इति द्वयोः मध्ये अंतरं ज्ञातुं न शक्यते। जीवु प्राणधारणे इति जीवः प्रमाण प्रमेय व्यवहारं करोति इति प्रमाता, प्रमाता एव जीवः इति उच्यते। परन्तु जीवः अनन्तरं साक्षी, जीवस्य जीवत्वं साक्षिणी आरोप्यते। आहत्य किं भवति? जीवः एव प्रमाता एव सर्वं व्यवहारं करोति, सर्वव्यवहारेषु संलिप्तः भवति। तस्मात् सर्वव्यवहाराणां प्रभावः अपि भवति। अयं प्रभावः, एतं प्रभावम् अधिकृत्य एव जीवः स्वयं जननं मरणं प्राप्नोति, सुखं दुःखं प्राप्नोति। यतो हि विषयैः सह तत्र तस्य तथा संगः अस्ति। तस्मात् रागद्वेषादिकं प्राप्य सुखी दुखी सर्वम् अनुभवति। वास्तविकतया तु साक्षी चैतन्यं यदस्ति तस्य तु संगः एव नास्ति। संगः नास्ति चेत् कथं सः सुखी दुखी भवेत्? परन्तु अत्र तादात्म्येन अहं साक्षी इति बोधः नास्ति। अहं साक्षी इति यदा उच्यते तदा द्रष्टा इति भवति। यथा न्यायालयेषु साक्ष्य सम्बन्धः भवति। कः एतस्य साक्षी कः इत्युक्ते प्रमाणं किं? द्रष्टा कः? तदा द्रष्टा प्रमाणं साक्षी सर्वम् इन्द्रियादिकम् अधिकृत्य उच्यते। वास्तविकतया इंद्रियादिकं सर्वम् अधिकृत्य यदा साक्षी उच्यते तदा एतदेव साक्षी कथनमेव द्रष्टा कथनमेव किम् उच्यते? जीवस्य प्रमातुः आरोपः। अतः आरोपात् साक्षिणी अपि सः आरोपः यदा भवति तस्य अवभासः भवति। एतस्य मूलं कारणं किमस्ति? साक्षी अनन्तरम् अन्तःकरणं प्रमातृत्वं यदस्ति द्वयोः मध्ये ज्ञानं नास्ति। अज्ञानम् एव अविद्या अस्ति। अविद्या एव आवरणमस्ति। यदा ज्ञानं भवति चैतन्यम् अंतःकरणम् इति पृथक् पृथक् बोधः भवति। चैतन्य अंतःकरणयोः भेदः स्पष्टः भवति। भेदे भाते। भेदः कदा स्पष्टः भविष्यति? भेदः यदा स्पष्टः भवति तदा ज्ञाननिवृत्तिः भवति। द्वयोः विषये यदा ज्ञानं भवति बोधः भवति, अज्ञाननिवृत्तिः भवति। अज्ञाननिवृत्तिः एव अविद्यानाशः अस्ति। अविद्यानाशः एव भेद स्पष्टता इति। भेदः यदा स्पष्टः भवति तदा आवृतौ तु विनष्टायाम्, अर्थात भेदः यदा स्पष्टः भवति आवरणनाशः भवति। भेदे भाते, भेदे स्पष्टे सति तत् जीवत्वमपि याति अपयाति दूरं गच्छति। इत्युक्ते अहं कः इति बोधः स्पष्टः भवति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। धन्यवादः स्वामी। ओम रिकॉर्डिंग स्थगयतु अनन्तरं धन्यवादः।